ओम तेजवत्ते स्वाहा इदं तेजवत्ते। ओम सत्याय स्वाहा इदं सत्याय। विघ्ननाशिन्ये स्वाहा इदं विघ्ननाशिन्ये। ओम सुरपिन्ने स्वाहा इदं सुरपिन्ने। विघ्ननाशिन्ये स्वाहा इदं विघ्ननाशिन्ये। ओम सुरपिन्ने स्वाहा इदं सुरपिन्ने। ओम कामनाय स्वाहा इदं कामनाय। मन्दजुहाय स्वाहा इदं मन्दजुहाय। ओम हृदे स्वाहा इदं हृदे। भौतिकाय स्वाहा इदं भौतिकाय। ओम सीताय स्वाहा इदं सीताय। ओम रामाय स्वाहा इदं रामाय। महिषाय स्वाहा इदं महिषाय। ओम शृङ्गिन्ये स्वाहा इदं शृङ्गिन्ये। ओम विकर्णपाय स्वाहा इदं विकर्णे। ओम भृकुटिन्ये स्वाहा इदं भृकुटिन्ये। ओम लज्जाय स्वाहा इदं लज्जाय। ओम दीर्घगुणाय स्वाहा इदं दीर्घगुणाय। धनुर्धराय स्वाहा इदं धनुर्धराय। जामिन्ये स्वाहा इदं जामिन्ये। ओम रात्रे स्वाहा इदं रात्रे। कमन्दकाय स्वाहा इदं कमन्दकाय। शशिप्रभाय स्वाहा इदं शशिप्रभाय। ओम ललाशिन्ये स्वाहा इदं ललाशिन्ये। ओम चञ्चलाय स्वाहा इदं चञ्चलाय। ओम दीप्ते स्वाहाय स्वाहा इदं भद्राय। ओम भगिन्ये स्वाहा इदं भगिन्ये। ओम भुवनं ओम त्र्यम्बकं यजामहि सुगन्धिरुचिवर्धनं ध्रुवारुकमिगबन्धनमृत्युर्मुच्यमामृतात् स्वाहा। एतं लङ्गोलेश्वराय। ओम त्र्यम्बकं यजामहि सुगन्धिपुष्टिवर्धनं ध्रुवारुकमिगबन्धनमृत्युर्मुच्यमामृतात् स्वाहा। इदम् आरणीश्वराय। ओम त्र्यम्बकं यजामहि सुगन्धिपुष्टिवर्धनं ध्रुवारुकमिगबन्धनमृत्युर्मुच्यमामृतात् स्वाहा। इदं महारुद्राय। ओम नारायण देवी धीमहि भगवते धीमहि तन्नो गौरी प्रचोदयात् स्वाहा। इदं गौरी दिव्ये। ओम अम्बे अम्बिके अम्बालिके नमारे अधिकर्षण।